श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं पञ्चदशाधिकशततमः सर्गः। तां तु पार्श्वे स्थितां प्रह्वां रामः सम्मेक्ष्य मैथिलीं हृदयान्तर्गतं भावं व्याहर्तुमुपचक्रमे। एषासि निर्जिता भद्रे शत्रुं जित्वा रणाजिरे पौरुषात् यदनुष्ठेयं मयैतदुपपादितम् उपपादितं गतो अस्म्यन्तममर्षस्य दर्शना सम्प्रमार्जिता अवमानश्च शत्रुश्च युगपन्निहतौ मया। अद्य मे पौरुषं दृष्टम् अद्य मे सफलः श्रमः अद्यति तीर्णप्रतिज्ञोऽहं प्रभवामद्य चात्मनः या त्वं विरहिता नीता चलचित्तेन रक्षसा दैवसं पादितो दोषो मानुषेण मया जितः। सम्प्राप्तमवमानं यस्तेजसा न प्रमाजति कस्तस्य पौरुषेणार्थो महताप्यल्पचेतसः। लङ्घनं च समुद्रस्य लङ्कायाश्चापि मर्दनं सफलं तस्य च श्लाघ्यमद्य कर्म हनुमतः। युद्धे विक्रमतश्चैव हितं मन्त्रयतस्तया सुग्रीवस्य ससैन्यस्य सफलोऽद्य परिश्रमः। विभीषणस्य च तथा सफलोऽद्य परिश्रमः। विगुणं भ्रातरं त्यक्त्वा यो मां स्वयमुपस्थितः विगुणं भ्रातरं त्यक्त्वा यो मां स्वयमुपस्थितः। इत्येवं वदतः श्रुत्वा सीतारामस्य तद्वचः मृगीवोत्फुल्लनयना बभूवाश्रुपरिच्छ्लुता। पश्यतस्तां तु रामस्य समीपे हृदयप्रयां प्रभूतान् यावसिक्रस्य पावकस्येव दीप्यतः। सबद्ध्वा भ्रकुटीं वक्त्रे तिर्यक्प्रेक्षितलोचनः। जनवादपयात् राज्ञो बभूव हृदयं द्विधा। सीतामुत्पलपत्राक्षीं नीलकुञ्चितमूर्धजाम् अवदद्वैवरारोहा मध्ये वानररक्षसां। यत्कर्तव्यं मनुष्येण दर्शनां प्रतिमार्जिता तत्कृतं रावणं हत्वा मयेदं मानकाङ्क्षिणः। निर्जिता जीवलोकस्य तपसा भावितात्मना अगस्त्येन दुरादर्श मुनिना दक्षिणेव दिक् विदितश्चास्तु भद्रं ते योऽयं रणपरिश्रमः। सुतीर्णः सुहृतां वीयान् वीर्यान्न त्वदर्थं मया कृतः। रक्षता तु मया वृत्तम् अपवातं च सर्वतः। प्रख्यातस्यात्मवंशस्य न्यङ्गं च परिमार्जिता। प्राप्तचारित्रसन्देहा मम प्रतिमुखे स्थिता। दीपो नेत्रातुरस्येव प्रतिकूलासि मे दृढां। तद्गच्छ त्वानुजानीद्य यथेष्टं जनकात्मजे। एतादश दिशो भद्रे कार्यमस्ति न मे त्वयां। कः पुमांसु कुले जातस्त्रियं परगृहोषितां। तेजस्वी पुनरादत्यात् सुहृल्लोभेन चेतसा। रावणाङ्गपरिक्लिष्टां दृष्टां दुष्टेन चक्षुषा। कथं त्वां पुनरादद्यां कुलं व्यपदि शम्महत्। यदर्थं निर्जिता मे त्वं सोऽयमासीदितो मया। नास्ति मे त्वय्यभिप्यवङ्गो यथेष्टं गम्यतामिति।
तद्यत व्याहृतं भद्रे मयैतत् कृत बुद्धिना लक्ष्मणे वात भरते कुरु बुद्धिं यथा सुखं शत्रुघ्ने वात सुग्रीवे राक्षसे वा विभीषणे निवेशय मनः सीते यथा वा सुख सुखमात्मनां नहि त्वां रावणो दृष्ट्वा दिव्यरूपां मनोरमां मर्षयत् यचिरं सीते स्वगृहे पर्यवस्थिताम् ततः प्रियार्ह श्रवणा तदप्रियं प्रियादुपश्रुत्य चिरस्य मानिनी मुपोच बाष्पं रुदति तदा भृशं राजेन्द्रहस्ताभिहते वल्लरी। इत्याश्रये श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे पञ्चदशाधिकशततमः सर्गः।